कर्णाभ्यां च मुगादधि यक्ष्मकं शीर्षण्यं मस्तिष्काद्यवाजाविबृहामिते श्रीवाभ्यस्तौष्णिमाभ्यक्कीकसाभ्यो नोप्यादे यक्ष्मन्दोषण्यमगुंसाभ्यां बाहुभ्यां विबृहामिते आन्द्रेभ्यस्ते बुधाभ्यो वनिष्ठो हृदयादधि यक्ष्मं मतस्नाभ्यां यक्ष्मकाशिभ्यो विबृहामिते पूर्वभ्यां यक्ष्मद्विश्रोणीभ्यां प्रमदाभ्यां यक्ष्मद्विश्रोणीभ्यां भासदाद्विगं ततो विबृहामिते मेहनाद्वलङ्करणाल्लोमकस्तेनखेभ्यः यक्ष्मं सर्वस्मादात्मनस्तमिमं विबृहामिते दधाति मदव्यो सानीति एकथा ब्रह्मण उपहरति एकदैव यजमान आयुस्तेजो ददाति इन्द्रः सोमं पिबतु क्षेमो अस्तु नः यजमानस्य गृहे नित्यकल्याणपरम्परावाप्तिरस्तु सम्पश्यामि प्रजाः अहम् इडप्रजसः मानवीः सर्वाः भवन्तु नः गृहे सन्त्वासञ्चा मिलिजुषा प्रजामानुद्धनं च रोचनो रोचमानः शोभनः कल्याणः अक्षतस्मै त्वं सुमते जातवे बहुलोकमग्ने गृणवस्योनम् अश्विनकं सपुत्रिणं वीरवन्तं गोमन्तकं प्रयन्नशते स्वस्ति पापयस्पति इन्द्रः सोमं पिबतु क्षेमो अस्तु नः